श्रीगुरुभ्यो नमः। अयि विद्वद्वरेण्याः श्रीनन्दकिशोरपत्तरकिनेवर्याः अथ श्री परमकारुणिक जगज्जन्मादि कारणीभूत परब्रह्म कृपाप्रसादासादित नानाभाषा वैभवाः गतेभ्यः 80 वर्षेभ्यः सातत्येन सुरभारती प्रचार प्रसार प्रवृत्तायाः संस्कृतभाषा प्रचारिणी सभायाः मुखपत्रभूतस्य जागतिक संस्कृत पत्रकारिता क्षेत्रं मूर्धनि अवस्थितस्य संस्कृत भवितव्यम् इति सुप्रसिद्ध साप्ताहिकस्य धुरीण संपादकत्व निर्वाहकाद्वितीय कीर्तिप्रभाभासिताः भारतीय रिजर्व बैंक इति परमोच्च वित्तीय संस्थायां सहायक व्यवस्थापक पदम् अलंकृत्य निवृत्ताः सन्तोपि अनवरत अखंड संस्कृत सेवाव्रताय बद्धपरिकराः नानाभाषा प्रयोग ज्ञानपारंगताः तत्रापि विशिष्य अप्रतिहत असाधारण संस्कृतांग्ल भाषा प्रभुत्वशालिनः प्रतिष्ठित वृत्तपत्रेषु राष्ट्रीय सांस्कृतिक वैचारिक समयोचित लेखन प्रज्ञा विशेषाः अखिल भारतीय स्तर दिगंतव्यापी संस्कृत पत्रकारिता ज्ञानपटवः अखिल भारतीय पत्रकार महासंघस्य गौरवशाली संस्थापक सदस्यत्व लक्षण विशिष्ट पदालंकृताः प्राच्यविद्यायाः तत्परिषदश्च वृत्तान्तम् आदाय सुदीर्घां ज्ञानगम्भीरां लेखमालां विरचय्य देशे विदेशे च सम्प्रकाश्य प्राच्यविद्यासम्मेलने इतिहास पुनरुज्जीवनकाराः संस्कृतपत्रकारिता जगतो मार्गदर्शकभूतस्य पत्रकारिता प्रपञ्च इति विलक्षणग्रन्थस्य रचयितारः विविधविषयाणां समूलज्ञानपुरस्सरं लेखनं विधाय वाग्देव्याः कण्ठाभरणायमानाः परमकर्तव्यनिष्ठाः ज्ञानवयोवृद्धाः तत्र भवन्तः मान्याः श्रीनन्दकिशोरपत्तरकिने महाभागाः कविकुलगुरुकालिदाससंस्कृतविश्वविद्यालयेन अस्मिन् मङ्गलमये वर्षे ज्येष्ठसंस्कृतविद्वत्संवर्गे महाकविकालिदाससंस्कृतवृत्ति राष्ट्रीयपुरस्कारेण सप्रश्रयं सादरं सानन्दं च सभाज्यन्ते।